ब्रह्म वैवर्त पुराणम श्री कृष्ण जन्म खंडः एकत्रिंशदधिकशततमोऽध्यायः शौनकादृशे प्रश्नतः सूतेन वह्निसुवर्णयोरुत्पत्ति कथनम्। शौनक उवाच अत्यपूर्वमुपाख्यानं श्रुतं परममद्भुतं सुगोप्यं च सुगोप्यं रम्यं रम्यं नभं नभं किमनिर्वचनीयं च कमणीयं मनोहरम्। सुदुर्लभा कथा प्रोक्ता पुराणेषु पुरातने एवं भूतं च सुदिनं कदास्माकं प्रविश्यति तज्जन्म सफलं धन्यं यत्र वैष्णवसंगमः। गर्भवासोच्छेदनं च कर्ममूलनिकृन्तनम् हरेदास्य प्रदं शुद्धं भक्तानां भक्तिवर्धनम् असाधु संग दुर्बुद्धि पापोन्मूलन कारणम् गणेश जन्मोपक्याणम् गणेश जन्मोपक्याणम् पुराणेषु सुदुर्लभम् तुलसीरधिकाख्यानम् किम पूर्व श्रुतं परम् अन्यद् यद् यद् गोपनीयं व्यक्तमव्यक्तमीप्सितम् सर्वं श्रुतं महाभाग परिपूर्णं मनोहरम् अधुना श्रोतुमिच्छामि वह्निरुत्पत्तिमीप्सिताम्। स्वर्णस्य च महाभाग तन्मे व्याख्यातुमर्हसि। सुत उवाच सामग्रीकरणं सृष्टेर्जलमेव हुताशनः तथैव प्रकृतिर्नित्या महानेव तथैव च यथा दिशो महाकाशो ययैव सृष्टिगोलकम् प्रकृतिर्महतश्च स्यात् यथाहंकार एव च यथैव शब्दस्तन्मात्रं तथैव च हुताशनः तथापि तत्समुत्पत्तिं कथयामि निशामय। एकदा सृष्टिकाले च ब्रह्मानन्त महेश्वराः श्वेतद्वीपं ययुः सर्वे द्रष्टुं विष्णुं जगत्पतिम् परस्परं च संभाषां कृत्वा सिंहासनेषु च ऊचुः सर्वे सभामध्ये सुरं ये पुरतो विभोः विष्णुगात्रोद्भवास्तत्र कामिन्यकमलकलाः तत्र नृत्यन्ति गायन्ति विष्णुगाथाश्च सुस्वरम् तासां च कठिनां श्रोणिं कठिनं स्तनमण्डलम् सस्मितं मुखपद्मं च दृष्ट्वा ब्रह्मा सुकामुकः मनोनिवारणं कर्तुं न शशाक पितामहः वीर्यं पपात चच्चाद लज्जया वाससा विभुः तद्वीर्यं वस्त्रसहितं प्रतप्तं कामतापतः क्षीरोदे प्रेरयामास संगीते विरते द्विज
जलाधुत्ताय पुरुषः प्रज्वलन् ब्रह्म तेजसा वास ब्रह्मण क्रोडे लज्जितस्य च संसदि एतस्मिन्नन्तरे रुष्टो जलाधुत्ताय सत्वरः प्रणम्य वरुणो देवान् बालं नेतुं समुद्यतः बालो दधार ब्रह्माणं बाहुभ्यां च भयाद्रुदन् किं चिन्नोवाच जगतां विधाता लज्जया द्विज बालकस्य करे धृत्वा चकाराकर्षणं रुषा वरुणश्च सभामध्ये तं चेक्षेप प्रजापतिः पपात दूरतो देवो वरुणो दुर्बलस्ततः मूर्छां सम्प्राप मृतवत् कोपदृष्ट्या विधेरहो चेतनं कारयामासामृतदृष्ट्या च शङ्करः सम्प्राप्य चेतनं तत्र तमुवाच जलेश्वरः वरुण उवाच बालो जले समुद्भूता बालो जले समुद्भूतो मम पुत्रो यमीप्सितः अहं गृहीत्वा यास्यामि ब्रह्मा मां ताडयेत् कथम् ब्रह्म उवाच पालक शरणापन्नो मयि विष्णो महेश्वर कथं दास्यामि भीतं च रुदन्तं शरणागतम् शरणागत दीनार्थं योण रक्षेद पण्डितः पच्यते निराये तावत् यावच्चन्द्रदेवाकरो उभयोर्वचनं श्रुत्वा प्रहस्य मधुसूदनः उवाच तत्र सर्वज्ञः सर्वेशश्च यथोचितम् श्रीभगवान् उवाच दृष्ट्वा तु कामिनी श्रोणिं वीर्यं धातु पपात तत् लज्जया प्रेरयामास श्रीरोधे निर्मले जले लज्जया प्रेरयामास क्षीरोधे निर्मले जले ततो बभूव बालस्य धर्मतो विधिपुत्रकः क्षेत्रज्ञश्च सुतः शास्त्रे वरुणस्यापि गौणतः महादेव उवाच यो वेद्यायोनि सम्बन्धो वेदेषु च निरूपितः शिष्ये पुत्रे च समता चेति वेदविदो विदुः मन्त्रं ददातु वरुणो विद्यां च भारकाय च पुत्रो विधातुर्वङ्निश्च शिष्यस्य वरुणस्य च विष्णुर्ददातु बालाय दाहिकां शक्तिमुज्ज्वलां सर्वदग्धो हुताशश्च निर्वाणो वरुणेन च विष्णुश्च दाहिकां शक्तिं ददौ तस्मै शिवाज्ञया मन्त्रं विद्यां च वरुणो रत्नमाला मनोहराम् क्रोडे कृत्वा च तं बालं चुचुम्ब मायया सुरः ब्रह्मणे च ददौ साक्षाद् विष्णु शङ्करयोरपि प्रणम्य विष्णुं ब्रह्मा च ययौ शम्भुस्वमन्दिरम् अग्न्युत्पत्तिश्च कथिता स्वर्णोत्पत्तिं निशामय
विलोक्य रम्भां सुश्रोणिं सकामो वह्निरेव च पपात वीर्यं चच्चाद लज्जया वाससा तथा विलोक्य रम्भां सुश्रोणिं सकामो वह्निरेव च पपात वीर्य चच्चाद लज्जया वाससा तथा उत्तस्थौ स्वर्ण पुञ्जश्च वस्त्रं क्षिप्त्वा ज्वलत् प्रभुः क्षणेन वर्धयामास स सुमेरुर्बभूवः हिरण्यरेतसंवह्निं प्रवदन्ति मनीषिणः इति ते कथितं सर्वं किं भूय श्रोतुमिच्छसि इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे उत्तरार्धे नारायणनारदसंवादे वह्निसुवर्णोत्पत्ति तेरनामैकत्रिंशदधिकशततमोऽध्यायः।